ॐ नमो भगवते वासुदेवाय ॐ श्रीकृष्णपरमात्मने नमः जातस्य ध्रुवकुल एव तुङ्गकीर्तेर् अङ्गस्य व्यजनिसुदस्सवेन नाम यद्दोषव्यदिदमधिः निहितमनावनं गतोऽभूत् पापोऽपि क्षितितलपालनाय वेना पौराद्यैरुपनिहितकठोरवीर्य सर्वेभ्यो निजबलमेव सम्प्रशंसन् भूचक्रेतवयजनान्ययं न्यरौत्सीत् सम्प्राप्ते हिदकदनाय तापसौख्ये मत्तोऽन्यो भुवनपतिर्न कश्च नेदी त्वन्निन्दावचनपरो मुनीश्वरैस्तै शापाग्नौ शलभद श्यामनायि वेन तन्नाशात्खलजनभीरुकैर्मुनीन्द्रैस्तन्मात्रा चिरपरिरक्षिते तदङ्गे त्यक्ताखे परिमदिता ददोरुदण्डात् ದೋರ್ದಂಡಮದೇ ತ್ಮವಿಸಿ ವಿಖ್ಯಾತ ಪ್ರದುರಿ ತಾಪೋಪದಿಷ್ಟೈ ಸೂತಾಧ್ಯ ಭೂರಿವೀದ್ಯ ವೇನಾಥ್ಯಾ ಕಬಳಿದಸಂಬರಿತ್ರೀ ಆಕ್ರಾಂತಂ ನಿಜದನುಷಕಾ भूयस्तां निजकुलमुख्यवत्सयुक्तैर्देवाद्यै समुचितचारुभाजनेषु अन्नाधीन्यभिलषितानि तानि तानि स्वच्छन्दं सुरभिदनुमधूदुहस्त्वम् आत्मानं यजति मगैस्त्वयित्रिधामन्नारब्धे शतदमवाजिमेदयागे स्पर्धालूषधमकैत्यनीचवेषो हृत्वाश्वं तव तनया पराजितोऽभूत् देवेन्द्रं मुहुरिति वाजिनं हरन्दं वह्नौ तं मुनिवरमण्डले जुहूषौ रुन्दाने कमलभवे क्रतो समाप्तौ साक्षात्त्वं त्वं मधुरिपुमैक्षता स्वयं स्वं वरमुपलभ्य भक्तिमेकां गङ्गा देवि हितपदः देव सत्रस्तं मुनिनिवहं हितानिशंसन्नैक्षिष्टा सनघमुखान् मुनी पुरस्तात् विज्ञानं सनखमुखोदितं ददान स्वात्मानं स्वयमगमोवनान्दसेवी तत्तादृक्पृधुवपुरीशसत्वरं मे रोगौ कम्प्रशमयवादगेहवासिन् सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द